श्रीपरमात्मने नमः रथषोडशोऽध्यायः श्रीभगवानुवाच अभयम् सत्त्वसंशुद्धिज्ञानयोगव्यवस्थितिः दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधत्यागः शान्तिरपैशुनम् दयाभूतेष्वलोलुप्तम् मार्दवम् ह्रीनचापलम् तेजक्षमाहृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदम् दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानम् चाभिजातस्य पार्थसमम् दैवी निवन्धाया सुरीमता माशुचः सम्पदम् दैवीम् अपि जातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशत् प्रोक्त आसुरम् पार्थमे शृणु च निवृत्तिञ्च च न विदुरासुराः न शौचम् नापि चाचारो न सत्यम् तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदा भुरनीश्वरम् अपरस्वरसम्भूतम् किमन्यत्कामहैतुकम् एताम् दृष्टिमवष्टभ्यनष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युक्रकर्माणक्षयाय जगतोहिताः काममाश्रित्य दुष्पूरम् दम्भमादमदान्विता मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिलेयाञ्च प्रलयान् तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः शापाशशतैर्बद्धाः कामक्रोधपरायणा गीहन्ते कामभोगार्थम् अन्यायेनाथसञ्चयान् इदमद्य मया लब्धम् किमम् प्राप्स्ये मनोरथम् भविष्यति पुनर्धनम् असौ मया हतः शत्रुर्हनिष्ये चापरानपि ईश्वरोऽहमहम् भोगी सिद्धोऽहम् बलवान् सुखी आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिश्य इत्यज्ञानभिमोहिताः नेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु चौ आत्मसम्भावितास्तब्धा धनमानमदान्विताः यजन्ते नामयज्ञैस्ते दंभेना दम्भेनाविधिपूर्वकम् अहङ्कारम् बलम् दर्पम् कामम् क्रोधम् च संश्रिता मामात्मपरदेहेषु व्यसूयका तानहम् द्विशतः क्रूरान् संसारेषु नराधमान् क्षिपां व्यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीम् यो निमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यतमाम् गतिम् त्रिविधम् नरकस्येदम् द्वारम् नाशनमात्मनः कामक्रोधस्तथा लोभक्तस्मादेतत्त्रयम् त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः ततो याति पराङ्गतिम् यश्शास्त्रविधिमुत्सृज्य या वर्तते काम न स सिद्धिमवाप्नोति न सुखम् न पराङ्गतिम् तस्माच्छास्त्रम् प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तम् कर्म कर्तुमिहार्हसि हरि ओम् तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः श्रीकृष्णार्पणमस्तु हरे नमः हरे नमः हरे नमः